सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथो विजयते तरां। नमो नमः सर्वेभ्यः। अद्य अस्माभिः केन्द्रीयसंस्कृतविश्वविद्यालयस्य शिक्षाशास्त्री इति पाठ्यक्रमस्य कश्चन प्रकल्पः आरब्धः। अत्र क्रमशः प्रत्येकस्यापि प्रश्नपत्रस्य अध्ययनम् अस्माभिः क्रियते, तथा च अत्र सम्पूर्णम् अध्ययनं भविष्यति इति कामये। आगच्छन्तु अद्य शिक्षाशास्त्री प्रथमवर्षस्य प्रथमसत्रार्धस्य भाषाशिक्षा इति प्रश्नपत्रस्य विषये ज्ञास्यामः। अत्र अद्य वयं भाषायाः अर्थः प्रकृतिः इति यः बिन्दुः वर्तते तस्योपरि अद्य वयं विचारं करिष्यामः, पठिष्यामः च। आगच्छन्तु, पठन्तु। भाषाशब्दस्य प्रयोगः अनेक अर्थेषु प्रचलितः वर्तते। भावाभिव्यक्तेः सर्वाणि साधनानि सामान्यरूपेण भाषा इति शब्देन कथ्यन्ते। यथा वयं भाषा इति ब्रूमः तर्हि तत्र भाषायाः विभिन्नानि रूपाणि वर्तन्ते। यथा साङ्केतिकभाषा, इङ्गितभाषा। यः मूकः अस्ति सापि वदति, सः साङ्केतिकरूपेण कश्चन सः प्रयोगः करोति, जानाति, केन सङ्केतमाध्यमेन सः व्यवहारं करोति, अतः सापि भाषा इति वयं ब्रूमः। परन्तु अत्र मानवानां या भाषा भवति, अर्थात् मानवानाम् इत्युक्ते या व्यक्तभाषा भवति, व्यक्तवाणी भवति, अत्र यत्र काश्चन शङ्का न भवन्ति, सा भाषा अत्र ग्राह्या। यद्यपि रामायणे गोस्वामी तुलसीदासेन उक्तमपि समुझै खग खग की कई भाषा, समुझै खग खग ही कई भाषा इति उक्तम्। अर्थात् खगस्यापि भाषा तैः प्रोक्तं। परन्तु अत्र सर्वतोभावेन मानवीयव्यक्तवाणी एव भाषा शब्देन ग्राह्या इष्टा च वर्तते। यतोहि मानवीयभाषा या भाषा भवति अत्र शङ्का न भवति। व्यक्तरूपेण वयं यद् ब्रूमः सः यः अस्माकं समक्षे भवति, उत वा यत्र कुत्रापि लेखनमाध्यमेन वा यत्र कुत्रापि सा किं भवति, स्पष्टं भवति। तत्र स्पष्टता अधिका भवति। इङ्गितभाषा उत वा साङ्केतिकभाषा या भवति, तत्र या कूटभाषा भवति, तत्र तादृशी स्पष्टता न भवति। यादृशी स्पष्टता मानवीयभाषासु मानवीयव्यक्तौ वाण्यां भवति, तादृशी स्पष्टता अन्यासु भाषासु न भवति। अतः अत्र भाषाशिक्षा इति विषये यदि ब्रूमश्चेत् उत वा भाषाविज्ञानम् इति ब्रूमश्चेत् तत्र भाषा इति शब्देन मानवीयभाषा ग्राह्या। आगच्छन्तु भाषाशब्दस्य व्युत्पत्तिः। कथं भाषाशब्दस्य सिद्धिः भवति, का प्रकृतिः, कश्च प्रत्ययः, केन सूत्रेण, कश्च अस्य व्युत्पत्तिः, विग्रहो वा। भाष्यते व्यक्तवाक् रूपेण अभिव्यज्यते उत वा उच्यते, अभिव्यज्यते, भाष्यते इति भाषा। अर्थात् येन रूपेण वयं ध्वनीनाम् उत वा विचाराणां प्रकटनं कुर्मः, सा भाषा इति सामान्यरूपेण वक्तुं शक्नुमः। अत्र भाषव्यक्तायाम् इति भ्वादिगणीयः धातुः वर्तते। तस्मात् धातोः गुरोश्च हलः अनेन आप्रत्ययः भवति। तथा च स्त्रीत्वविवक्षायां अजायदष्टाप् अनेन सूत्रेण टाप् प्रत्ययो च भवति। तथा भाषा इति शब्दः सिद्ध्यति। अग्रे भाषा अत्र काश्चन बिन्दवः सन्ति।
भाषा इति शब्दस्य स्पष्टार्थं लिखितमस्ति अत्र सार्थकध्वन्यात्मकशब्दसमूहः एव भाषा। ब्रूमश्चेत् भाषा मया पूर्वमेव उक्तं पशूनां पक्षीणामपि भाषा अस्ति, सा तत्र स्पष्टता तादृशी नास्ति। यतोहि पूर्वं भवति स्म, परन्तु अधुना किमस्ति तत्र स्पष्टता नास्ति। वयं ज्ञातुं न पारयामः ते किं वक्तुम् इच्छन्ति अथवा किं वदन्ति इति वयं न ज्ञातुं शक्नुमः। अतः तत्र शब्दसमूहः सार्थकः नास्ति इति वक्तुं शक्नुमः। भाषणादिभाषा यद् वयं वक्तुं पारयामः सैव भाषा भवति। अस्तु, भावाभिव्यक्तेः साधकः वर्तते भाषा। अहं यद् वदामि यद् वक्तुम् इच्छामि तस्य साधनरूपेण का अस्ति भाषा। यदि भाषा नास्ति चेत् वयं स्वभावानां प्रकटनं कर्तुं नैव शक्नुमः कदापि। अस्तु, ध्वनेः विकसितरूपं भवति भाषा। ध्वनिः या भवति, ध्वनिः ये वर्णाः सन्ति तेषां ध्वनेः विकसितरूपं यदा वर्णाः मिलित्वा पदानि भवन्ति, अतः तेषां वयम् उच्चारणं कुर्मः, सैव भाषा इति। अतः ध्वनेः विकसितरूपं। भाषा परस्परं सम्पर्कस्य माध्यमः वर्तते। कश्चन व्यक्तिः अस्ति अस्माकं समीपे, तस्य कृते यदि वयं किमपि ब्रूमश्चेत् तर्हि का आवश्यकी भाषा आवश्यकी। माध्यमः कश्चन माध्यमः वार्तालापकरणस्य उत वा स्वभावानां प्रकटनम् आदानप्रदानं कर्तुं कश्चन माध्यमः अपेक्षितः। स माध्यमः भवति भाषा। अस्तु, अनन्तरं वयं पश्यामः बहुभिः विद्वद्भिः भाषायाः परिभाषाः लिखिताः उच्चारिताः। तर्हि अत्र प्रथमा परिभाषा वर्तते स्फुटवाकरणोपात्तौ भावाभिव्यक्तिसाधकः संकेतितो ध्वनिभ्रातः सा भाषेत्युच्यते बुधैः। कपिल आचार्येण इयं परिभाषा उक्ता। स्फुटवाकरणोपात्तौ यत्र स्पष्टता भवति, स्पष्टकरणस्य यत् करणं भवति सा भाषा। भावाभिव्यक्तिसाधकः भावानां परस्पर आदानप्रदानकरणार्थं किं भवति साधकः, अर्थात् साधनं करणं हेतुः का भवति भाषा भवति। वयं स्वभावानां परस्परं उत वा यस्य कस्यापि समक्षे वयं प्रस्तुतं कर्तुम् इच्छामश्चेत् तत्र भाषायाः आवश्यकता भवत्येव। संकेतितो ध्वनिभ्रातः यत्र कुत्रापि वयं किं पश्यामः सांकेतिकी भाषा अपि उपयुज्यते। अस्तु, तर्हि अग्रे सा भाषा इति उच्यते बुधैः पंडितैः सा भाषा उच्यते। या भावाभिव्यक्तेः साधनं भवति, स्फुटवाक् भवति, अर्थात् यत्र स्पष्टता भवति, स्पष्टतायाः करणं या सांकेतिका भवति, ध्वनिभ्राता ध्वनिरूपा भवति, सा भाषा इत्युच्यते बुधैः। अस्तु, तर्हि अग्रे गच्छामः। लोकव्यवहारे प्रचलिता वागेव भाषा इति ब्राह्मणग्रन्थेषु वर्णितम् अस्ति। लोकव्यवहारे यद्वयं ब्रूमः, व्यवहारं कुर्मः, यत्किमपि वदामः सैव भाषा, वाक् एव भाषा इति ब्राह्मणग्रन्थेषु वर्णितं वर्तते। अनन्तरं भाष्यकारः पतञ्जलिः वदन्ति भावबोधक अर्थप्रत्ययक उच्चारिता ध्वनिरेव भाषा। अर्थात् भावबोधक भावानां ज्ञानं भावग्रहणं येन भवति उत वा अर्थप्रत्ययक येन अर्थः अवगम्यते, अर्थः गम्यते, उच्चारितः ध्वनिः एव भाषा भवति। अस्तु इति भाष्यकारेण पतञ्जलिना उक्तम्।
ध्वन्यात्मकशब्दैः अर्थप्रकटनं भाषा इति स्वीट् महोदयः कश्चन वैदेशिक अथवा पाश्चात्य विद्वान् भाषावैज्ञानिकः वर्तते। तेन उक्तं ध्वन्यात्मकशब्दैः अर्थप्रकटनं भाषा। ध्वन्यात्मकशब्दैः ध्वनिरूपाय ये शब्दाः भवन्ति, ध्वनिरूपाः ये शब्दाः भवन्ति, तेषाम् अर्थप्रकटनं नाम भाषा। अर्थात् ते शब्दाः एव येषां शब्दानाम् अर्थप्रकटनं भवति तेव शब्दाः भाषारूपेण कथ्यन्ते इति भावः तेषाम्। अनन्तरं पश्यामश्चेत् अनन्तरमस्ति विचारः आत्मनः ध्वनिरहिता वार्ता। वार्ता इति उच्यते विचारः आत्मनः। यदा वयं बहिः न वदामः, केवलम् आत्मनि वा ब्रूमश्चेत् सा ध्वनिरहिता, तत्र वयं शब्दानां प्रयोगं न कुर्मः, अतः सा वार्ता इति कथ्यते। एषा यदा मुखेन, एषा एव वार्ता, सैव वार्ता यदा मुखेन प्रकटीभवति, अतः यदा वयं वर्णानां प्रयोगं कुर्मः, मुखेन शब्दानाम् उच्चारणं कुर्मः, तदा सैव वार्ता भाषा इति परिवर्तते, भाषारूपेण उच्यते इति केन उक्तं? प्लेटो महोदयेन उक्तम्। भाषा मनुष्याणां सा चेष्टा अभिधीयते यया मानवाः स्वोच्चारणोपयोगिभिः शरीरावयवैः उच्चारितानां पदानां माध्यमेन स्वविचारान् प्रकटयति इति डॉक्टर मंगल देव शास्त्री महोदयेन उक्तं। सा चेष्टा विधीयते यया स्वोच्चारणोपयोगिभिः, यद् वयं वक्तुम् इच्छामः शरीरावयवैः, वयं किं कुर्मः? हस्तादिभिः यत्किमपि कुर्मः, संकेतम् इत्यादिकं कुर्मः, तथा सैव पदानां माध्यमेन स्वविचारान्, उच्चारितपदानां वयं यत्किमपि ब्रूमः, स्वविचारान् प्रकटयामश्चेत् सैव भाषा इति तैः प्रोक्तम्। अस्तु, भवन्तः ज्ञास्यन्ति इति, भवन्तः अवगच्छन्ति इति अहं कामये इति मे विश्वासः। भवन्तः सम्यक् रूपेण अवगच्छन्ति। यत्र यदि भवन्तः अत्र किमपि वक्तुं वा, यत्र या वा कापि समस्या अथवा भवतां शङ्का अस्ति चेत् कामेण्ट् माध्यमेन तत्र लेखितुं भवन्तः शक्नुवन्ति। अनन्तरं लिखितमस्ति भाषा यादृच्छिक वाचिक ध्वनिसंकेतानां सा पद्धतिः वर्तते यया मानवाः परस्परविचाराणाम् आदानप्रदानं कुर्वन्ति। मानवाः तत् भाषा यादृच्छिक वाचिक ध्वनिसंकेतानां, वाचिकः अस्ति ध्वनिसंकेतानां सा पद्धतिः, अत्र विचारणीयमस्ति। पद्धतिः वर्तते भाषा एका, यया पद्धत्या किं भवति? मानवाः परस्परविचाराणाम् आदानप्रदानं कुर्वन्ति, कर्तुं शक्नुवन्ति इति वयं ज्ञास्यामः। एतावता यत् भाषा माध्यमः अस्ति, साधनः अस्ति, साधकः अस्ति, कारणमस्ति। कस्य? भावाभिव्यक्तेः परस्परं व्यवहारं साधयितुं कश्चन माध्यमः अपेक्षितः, सैव भाषा। स च माध्यमः भाषा। भाषां विना वयं स्वविचाराणाम् उतवा यत्किमपि परस्य वक्तुं न पारयामः, उतवा किमपि वक्तुं व्यवहारं कर्तुम् एव न पारयामः इति। अतः एतावतः भवन्तः अवगतवन्तः इति मे विश्वासः। अत्र भाषायाः अनेक रूपाणि उक्तानि। भाषायाः अनेक रूपाणि वयं पूर्वमपि श्रुतवन्तः। किं भाषा, बोली इत्यादिकम् अस्ति किल, सैव भाषायाः रूपाणि सन्ति। अतः अत्र भाषायाः अनेक रूपाणि भवन्ति। पश्यन्तु, यथा मूलभाषा भवति, यस्य कस्यापि भाषायाः एका मूलभाषा इति भवति, सैव मूलभाषा इत्युच्यते। अपरा च भवति परिनिष्ठिता परिष्कृता च भाषा।
यस्यां भाषायां वयं किं लेखन वा साहित्यं लेखितुं पारयामः सैव भाषा परिनिष्ठिता भाषा, यत्र कापि शङ्का न भवति। सम्यक् साधुरूपेण वयं शब्दानां पदानां वा प्रयोगं कुर्मः, वदामः, सैव परिनिष्ठिता भाषा इत्युच्यते। विभाषा इत्यपि भवति। विभाषा भवति परिनिष्ठितभाषायाः अन्तर्गते एव विभाषा आगच्छति। विभाषायाः यत् स्थानीयभाषा इत्यपि उच्यते। विभाषा नाम स्थानीयभाषा। स्थित्यनुसारेण इयं भाषा भिन्ना भिन्ना भवितुं शक्नोति। यथा हिन्दीभाषायाः अनेकाः विभाषाः, यथा राजस्थानी, पञ्जाबी, गुजराती, मराठी इति सर्वाः अपि भाषाः हिन्दीभाषायाः उपभाषाः। एवं रूपेण बोली अपि भवति। व्यक्तिगतबोली, व्यक्तिगतभाषा इत्यपि भवति। अपभाषा अपि भवति। यद्वयं ब्रूमः महाभाष्यकारेणापि लिखितं ब्राह्मणेन न म्लेच्छितव्यैः नापभाषितव्यैः, अर्थात ब्राह्मणेन न म्लेच्छितव्यैः अर्थात अपभाषणं नैव कर्तव्यं कदापि। ब्राह्मणेन तो अवश्यमेव न कर्तव्यं, परन्तु भवन्तः ये केऽपि सन्ति तेऽपि न कुर्वन्तु। एवं रूपेण भाषायाः अनेकानि रूपाणि अस्माभिः दृष्टानि। एवं रूपेण अत्र एतावता वयं ज्ञातवन्तः भाषायाः सामान्यर्थः। भाषा इत्युक्ते किं, का भाषा अत्र ग्राह्या? मानवीयभाषा एव अत्र सर्वतोभावेन ग्राह्या। यतोहि सैव स्पष्टा, अत्र एकापि शङ्का वा समस्या वा न भवति। सा अवगच्छते, तत्र शङ्का न जायते। अतः सैव भाषा अत्र भाषारूपेण गृह्यते। इतः परं भाषायाः प्रकृतिः, अतः भाषायाः स्वरूपम् उत तस्य व्यवहारः उत बिहेवियर् वा इत्यपि वक्तुं प्रकृतिः नेचर् इति कथमस्ति भाषायाः। तर्हि भाषा गतिशीला परिवर्तनशीला च अस्ति। अर्थात भाषायां निरन्तरं परिवर्तनम् आगच्छत्येव। पश्यन्तु, अस्माकं संस्कृतभाषायामेव पूर्वं किम् आसीत्, वैदिकसंस्कृतिः, तत्र शब्दाः अपि तादृशाः एव। कालानन्तरं किम् आसीत्, तत्र प्राकृतिकं जातम्। अनन्तरम् इदानीं तु किं, सरलसंस्कृतमानकम् इति कश्चन प्रकल्पः आरब्धः। अर्थात् सरलसंस्कृतमाध्यमेन सरलसंस्कृतं वक्तव्यम्। अत्र कठिनानां पदानां प्रयोगं न करणीयं, तथा न करणीयं। यदा आवश्यकं नास्ति चेत् न करणीयं, सरलमाध्यमेन वक्तव्यम् इति भाषायाः एषः कश्चन परिवर्तनमेव। अतः भाषा परिवर्तनशीला गतिशीला च वर्तते। भाषा अर्जित सम्पत् अस्ति। भाषा वयं गर्भात् एव किं नीत्वा नागच्छामः। वयम् अत्र समाजे एव भाषायाः अभ्यासं कुर्मः। यः भाषायाः अभ्यासं करिष्यति तस्य वा सा भाषा सम्यक् रूपेण सा ज्ञास्यति। अतः भाषा अर्जत् सम्पत् वर्तते, तस्य अर्जनं कर्तव्यं। सा पैतृकसम्पत्तिः नास्ति। मम पितुः किम् आङ्ग्लभाषां जानन्ति चेत् अहमपि ज्ञास्यामि इति अत्र नास्ति। यदि अहं प्रयासम् अभ्यासं च करिष्यामि, तदैव अहम् आङ्ग्लभाषां ज्ञास्यामि उत संस्कृतभाषां ज्ञास्यामि। अतः अभ्यासं कुर्वन्तु इति अनेन ज्ञायते। भाषा यस्य कस्यापि सम्पत् नास्ति, अर्जित सम्पत् अस्ति। अतः अर्जनं कुर्वन्तु ध्यानेन। भाषा मानवस्य अक्षयनिधिः अर्थात् अमूल्या निधिः वर्तते। भाषा अनुकरणशीला वर्तते। भाषायाः अनुकरणं भवति। यदा वयं पठामः इंग्लिश कोचिंग मध्ये वयं गच्छामः उत अन्यत्रापि संस्कृत भारती इति वयं यदि गच्छामश्चेत् तत्र किं कुर्मः, एकं वा उत
यः न जानाति सः एकमेकं शब्दम् अध्यापकः उच्चारयति, अनन्तरं वयम् अनुकरणं कुर्मः ज्ञास्यामः। एवं रूपेण भाषा आगच्छति, अतः अनुकरणशीला वर्तते। भाषायाः भौगोलिकसीमा भवति। कथं, यदि वयम् उत्तराखण्डे स्मः चेत् तत्र गढ़वाली इति उत तत्र भाषायां तत्र शब्देषु भिन्नता भवति। हिन्दीभाषायामपि तत्र भिन्नता भवत्येव। संस्कृतभाषायाम् उच्चारणे वा कश्चन भिन्नता भवति, काश्चन भिन्नताः तत्र भवत्येव भौगोलिकरूपेण। अस्तु, अनन्तरमस्ति भाषा विचाराणां भावानां च व्यक्तकरणस्य साधनमस्ति। भाषा विचाराणां भावानां च व्यक्तकरणस्य साधनमस्ति इति वयं पूर्वमेव ज्ञातवन्तः। विचाराणां भावानां च व्यक्तकरणस्य साधनम् एव भाषा अस्ति। भाषा एका प्रणाली अस्ति। एका भाषा एका सांस्कृतिकसम्पत् अस्ति। भाषायामेव अस्माकं संस्कृतिः निहिता वर्तते। यतोहि वयं वदामः एव किं, भारतस्य प्रतिष्ठिते द्वे संस्कृतं संस्कृतिः तथा। अतः संस्कृतं, परन्तु तत्र संस्कृतं न केवला भाषा, अत एव उक्तं संस्कृतं वा कापि भाषा वा अस्माकं संस्कृतिः भवति, स अस्माकं गौरवं भवति इति वयं वक्तुं पारयामः। अस्माकं तत्र गौरवं, धनं वा सम्पत् भवति अस्माकं। यदा वयं स्वभाषां ब्रूमश्चेत् तदा वयं गर्वम् अनुभवामः इति अस्य भावः। अनेन रूपेण वयम् अस्य भावं स्वीकरिष्यामः, कर्तुं शक्नुमः वा। तर्हि अद्य अस्माभिः पठितं, किं किं पठितं, भाषायाः कः अर्थः, अत्र भाषाशब्देन किं ग्राह्यं, कथं तस्य विश्लेषणम् अस्ति इति वयम् अत्र वयं पठिष्यामः। भाषायाः परिभाषा परीक्षायामपि एवं रूपेण एव लिखन्तु। यदि आगच्छति चेत् भाषायाः अर्थः, प्रकृतिश्च, उत भाषायाः प्रकृतिः, भाषायाः अर्थः, तर्हि एवं रूपेण बिन्दुरूपेण लिखन्तु। तत्र एवं रूपेण एका वा तिस्रः वा परिभाषाः तत्र लिखन्तु। तेषां केन उक्तम् इत्यपि लिखन्तु। रिफ्रेन्स् इति वदामश्चेत् तर्हि लिखन्तु, कुतः इयं परिभाषा मया उद्धृता, तेन प्रभावः जायते। अतः एवं रूपेण भवन्तः अनुदिनम् एवं वयं पठिष्यामः। क्रमशः अद्य अस्माभिः भाषाशिक्षा इति विषयम् आरब्धम्। अनन्तरं क्रमशः विषयरूपेण एकं बिन्दुरूपेण वयम् अग्रे पठिष्यामः। भवन्तः आगच्छन्तु, सरलमाध्यमेन पठन्तु, तथा च अस्य प्रचारप्रसारमपि कुर्वन्तु। चैनल् इत्यस्य सब्स्क्रैब् इत्यपि कुर्वन्तु, स्वसहायं प्रदास्यन्तु इति कामये। अस्तु, मे विश्वासः वर्तते यत् भवन्तः यत् मया पाठितम् उत यत् मया विचारितम् अस्माभिर्वा पाठितं तत् भवन्तः सम्यक् रूपेण अवगतवन्तः इति मे विश्वासः। अस्तु, पुनर्मिलामः। नमो नमः, धन्यवादः।